श्री सौन्दर्यलहरी श्लोकं ट्वेन्टि सिक्स् टु तर्टि विरिञ्चिः पञ्चत्वं व्रजति हरिराप्नोति विरतिं विनाशं वी कीनाशो भजति धनदो याति निधनम् वितन्द्री माहेन्द्री विततिरपि सम्मिलितदृशा महासंहारेऽस्मिन् विहरति सति त्वत्पतिरसौ जपो जल्प शिल्पम् सकलमपि मुद्रा विरचना गतिः प्रादक्षिण्यक्रमणम् अशनाद्याहुतिविधिः प्रणामः संवेशः सुखमखिलमात्मार्पणदृशा सपर्यापर्यायः तव भवतु यन्मे विलसितम् सुधामप्यास्वाद्य प्रतिभय जरा मृत्युहरिणीम् विपद्यन्ते विश्वे विधिशतमखाद्यादिविशदः करालं यत् कबलितवतः कालकलना न शम्भोस्तन्मूलम् तव जननिताटङ्कमहिमा किरीटं वैरिञ्चम् परिहर पुरः कठोरे कोटीरे स्खलसि जहिजम्भारिमकुटम् प्रणम्रेष्वेतेषु प्रसभमुपयातस्य भवनम् भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते स्वदेहोद्भूताभिः गृणिभिरणिमाद्याभिरभितः निषेव्ये नित्ये त्वाम् अहमिति सदा भावयति यः किमाश्चर्यं तस्य त्रिनयनसमृद्धिम् त्रिनयतः महासंवर्ताग्निः विरचयति नीराजनविधिम्